ॐ श्री गणेशाय नमः। ॐ श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ शिवध्यानम्। ॐ वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ नमः शिवाय। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा जाश्च तुष्पदा स्त्रिपदा जाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अनुवालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः यदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः साम जजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भीषुभ्रिवार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्ञायास्य पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोष्येहा भवत्पुनः ततो विख्वङ्गक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः सम्भृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्ष्यन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोष्या
आसीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानान् अवधनन् पुरुखं पशुं जदनेन जदनमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्नो ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं यष्णन्निखाण मुम्म इखाण सर्वलोकं मयिखाण हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्यो धराचीः पराशुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेडयीमहे अशौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जाश्च ते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते खुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋजं वाचं प्रपद्ये मनोजजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचितारुजे वसु अभिखुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य
तुभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौषमिन्द्रा सोमाशुविताय संजोः शन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो जस्य छयाय जिन्वथ आपो जनजथा च नः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृतेद्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृतेद्रिगुंहमा ज्योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जुवस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम सरदः शतं जीवेम सरदः शतगुं शृणुयाम सरदः शतं पब्रवाम सरदः शतमदीनाः श्याम सरदः शतं भूयश्च सरदः शतात्त हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नामा शिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रन्तन्नयाशुव ओम द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम्
गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा जाश्च तुष्पदा स्त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अनुवालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः साम जजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भीषुभिर्वार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्ञायास्य पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोष्येहा भवत्पुनः ततो बिख्वङ्गक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः सम्भृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्ष्यन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अवधनन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां
देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् जिष्णन्निखाण मुम्म इखाण सर्वलोकं मयिखाण हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्यो धराचीः पराशुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागुं हेडयीमहे अशौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जाश्च ते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते खुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋजं वाचं प्रपद्ये मनोजजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमा शुविताय संजोः शन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो जस्य
तस्य छयाय जिन्वथ आपो जनजथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि धृतेद्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृतेद्रिगुंहमा ज्योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जुस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम सरदः शतं जीवेम सरदः शतगुं शृणुयाम सरदः शतं पब्रवाम सरदः शतमदीनाः श्याम सरदः शतं भूयश्च सरदः शतात्त हरि ओम स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ओम शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्त्ययाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुं रसो यस्साम सर्वेखां एवैनमेतद्वेदानागुं रसेनाभिखिञ्चति हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा जाश्च तुष्पदा स्त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अनुवालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु
यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः साम जजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिन् चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भीषुभिर्वार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतस्पृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्ञायास्य पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोषेहा भवत्पुनः ततो विख्वङ्ग्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्ष्यन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अवधनन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्नो ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् यष्णन्निखाण मुम्म इखाण सर्वलोकं मयिखाण हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्यो
धराचिः पराशुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडयीमहे अशौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जाश्च ते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौ जैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते खुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋजं वाचं प्रपद्ये मनोजजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचितारुजे वसु अभिखुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौषमिन्द्रा सोमाशुविताय संजोः शन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो जस्य छयाय जिन्वथ आपो जनजथा च नः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृतेद्रिगुं हमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्ष्यन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्ष्यामहे धृतेद्रिगुं हमा ज्योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जुवस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्
हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्त्ययाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्नयाशुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ॐ सर्वेखां वा एकवेदानागुं रसो यस्साम सर्वेखां एवैनमेतद्वेदानागुं रसेनाभिखिञ्चति हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा जाश्च तुष्पदा स्त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अनुवालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः साम जजुगुंखि यस्मिन् प्रतिष्ठिता रथिना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भीषुभ्रिवार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतस्पृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्ञायास्य पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोष्येहा भवत्पुनः ततो बिख्वङ्गक्रामस्सासनानसने अभि
ततो विराड जायत विराजो अधिपूरुखः स जातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अवधनन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्नो ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं यष्णन्निखाण मुम्म इखाण सर्वलोकं मयिखाण हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्यो धराचीः पराशुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेडयीमहे अशौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जाश्च ते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते खुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोके तनये मानयायुखि मानो
गोखुमानो अस्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋजं वाचं प्रपद्ये मनोजजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचितारुजे वसु अभिखुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौषमिन्द्रा सोमाशुविताय संयोः शन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो जस्य छयाय चिन्वथ आपो जनजथा च नः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृतेद्रिगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्ष्यन्तां मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्ष्यामहे धृतेद्रिगुंहमा ज्योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जुस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम सरदः शतं जीवेम सरदः शतगुं शृणुयाम सरदः शतं पब्रवाम सरदः शतमदीनाः श्याम सरदः शतं भूयश्च सरदः शतात्त हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महजम् ॐ विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम
नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रन्तन्नयाशुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ॐ सर्वेषां वा एकवेदानागुंरसो यस्सां सर्वेषां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टसुशान्तिर्भवतु नमः पार्वतीपतये हर हर महादेव यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्री रुद्रीपाठसहित रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रियतां न मम ओम श्री शाम्ब सदा शिवार्पणमस्तु हर हर महादेव हर हर महादेव हर हर महादेव श्री हरेश्वराय नमः ओम।